wish you a Merry Christmas. We wish you a Merry Christmas. We wish you a Merry Christmas and a Happy New Year. सर्वेषां मम कृते क्रिस्मस् दिनाशंसा। वयम् एकं सद्वचनं शृणुमः वा? युष्माकं हस्तौ मा सारसः भवेत्। युष्माकं प्रवृत्तीनां फलं लभेत्। धन्यवादः। वयम् एकं सत्कर्मं करवामः वा? विनयेन शान्तेन च वदनीयम्। अहम् एकवारमपि वक्ष्यामि वा? विनयेन शान्तेन च वदनीयम्। धन्यवादः।